नमामि शम्भुं पुरुषं पुराण नमामि सर्वद्गमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययम् उमापति लोकगुरुं नमामि नमामि दारिद्र्यविदारणं त नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं त नमामि संहारकरं नमामि। नमामि गौरी प्रियमव्ययन्तं नमामि नित्यं क्षरमक्षरं त नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमादम्। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्याथितं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रत्त नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति।